namah hari om gananam tva ganapati kum havamahe kavim kavinam upamashravastamam jeshtharajam brahmanam brahmanastvata alashrunvannoti bhissidasadanam Shri Mahaganadhipataye Namaha Asya Shri Rudrasya Prasthrasya Aghora Rushihi Anushtuk Chandaha Sankarshana Murti Swarupo Yosavaditya Paramapurusha Swayesha Rudro Devata Agnikratu Jaramaya Mishtakaya Gumsata Rudriye Japabhijeke Viniyoga Namashyambhaveja Agnihotratmane Angushthabhyan Namaha Mayobhaveja Darishapurnamasatmane Tarjaribhyan Namaha Namashyankarayaja Chaturmasyatmane Majjamabhyan Namaha Mayaskarayaja Nirudhapashubandhatmane Anamikabhyan Namaha Namashyivayaja Jyotishtomātmane kanishthikābhyān namaha Sivatarāyata sarvakrutvātmane karatalakarapushthābhyān namaha Namashyambhaveja agnihotrātmane hrudayāya namaha Mayobhaveja darishapurnamāsātmane shirase svāha Namashyankarāyata chaturmāsyātmane sikhāyai vashat Mayaskarayata Nirudhapashubandhatmane kavajayaham Namashivayata Jyotishtomatmane netratrayaya vaushat Sivatarayata Sarvakratvatmane hastraya phat Bhurbhurasuvaromiti digbandhaha Jhanam Apatalanabhastalantabhuvana brahmandamabhispurat Jyotishpatika lingamouli vilasat purnendu vanta mrutaihi Astokaplutamekamishamanisham rudraluva kanjapan Jaye dipsita siddhaye dhruvapadam viprobhishinchet sivam Brahmandam vyapta deha bhasita himaruja bhasamana bhujangaihi Kanthe kalah kapardah kalitashishikalah chandakodhanahasah Triyaksha rudraksha malasulalita pukushashyambhavamurti bhedah Rudra shri rudra sukta prakatitaribhavarah prayachchandu saukhyam Om namo bhagavate rudraya Om nam Namaste Rudramanyava Uto Daishave Namaha Namaste Astudhanvane Bahubhya Matade Namaha Yata Isha Sivatama Sivam Bhagavate Dhanuho Sivacharamya Yata Vatayana Rudramrudaya Yate Rudra Sivatanura Ghora Papakashini Tayanastanu Vashantama Yagirishanta Vichakasi Yamishaṁ girishaṁ tahaste viparśyastave Shivaṁ girikrataṁ kurumāhikum sīpuruṣaṁ jagata Shive navacasātva girishācchāvadāmasi Yathānas sarvamijyagata yakṣvakum sumanā asata Adhyavocha dadhibhakta prathamo devya bhishaka Ahikuscha sarvān jambhayan sarvāscha yātu dhānyaha Asavyastāmra aruna utababhrusvu mangalaha Ye chemākum rudra abhito dikṣasrita sahasrachopaiśākum hena jīmahe Asavyabhasarpatinilagribha vilohitaha Utainam gopā adrushan adrushan vadahārjaha Udainam Vishwa Bhutani Sadrushko Mrudayadinaha Namo Astuni Lagrivaya Sahasrakshaya Midhuche Adhoye Asya Satvano Hantebhyokaran Namaha
प्रमञ्जधन्वरस्त्वमुभयोरात्मयोर्जाम् याश्च देहस्त इह वर्परता भगवो भव अवदत्यधनुष्वकम् सहस्राक्षसितेषु धे निशील्यशैल्यानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपद्मिनो विशल्यो बाणवागुम्भुता अनेशन्धस्येष व आभुरस्य निषङ्गधिः या ते हेतर्मेढुष्टमहस्ते बभूव ते धनुः तयास्मानुष्णतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् दवधन्वने परिते धन्वनो हेतिरस्मान्मृणक्तुभिश्वतः अधो ययुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय त्रिषीमते पथीनाम् पतये नमो नमो बभ्रुशाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्येत्यैकताम् पतये नमो नमो रुद्राय तकाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय कपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्रवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण युधिवते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निजेदवे परिचरायारण्यानाम् पतये नमो नमः श्रुकामिभ्यो जिघागुम् सद्भ्यो मुष्णताम् पतये नमो नमो ध्यानक्तञ्जलभ्यः प्रकृन्दानाम् पतये नमो नम उष्णीषिणे गिरिजराय कुलुञ्जानाम् पतये नमो नम युष्मद्भ्योरन्वामिभ्यश्च वो नमो नम आतङ्गानेभ्यः प्रतितधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आशीरेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमः नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्देभ्यश्च वो नमो नम उगणाभ्यस्तृगुम्भतेभ्यश्च वो नमो नम वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमस्येनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निहारेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वरिभ्यश्च वो नमो नमस्य भ्यश्रमदिभ्यश्च वो नमः
namo bhavaya ja rudraya ja namah sarvaya ja pashupataye ja namo nilagreevaya ja siddhikanthaya ja namah pravartire ja vyuktakeshaya ja namah sahasrakshaya ja shatathanvane ja namo girishaya ja sipivishtraya ja namo vidhushtamaya ja shumare ja namo ahraswaya ja vamanaya ja namo brahate ja varishiyase ja namo vrukhaya ja samvrdhane ja namo agriyaya ja prathamaya ja namo आशवे चाजिराय जनमश्चीघ्रियाय चशीभ्याय जनम ओन्याय चावस्वन्याय जनमस्रोदस्याय चद्दीप्याय चा नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो ऊर्ध्वर्याय च खल्याय च नमः श्रोत्याय चापधान्याय च नमो वन्याय च कक्षाय च नमः श्रमाय च प्रतिश्रमाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चामभिन्नते च नमो भर्मिले च वरोधिले च नमो भिल्मिले च कवचिले च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृताय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेधवेराजुधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्साय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कुर्याय च नमः याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय चालाद्याय च नमः शिष्प्याय च भेण्याय च नमः शिखत्याय च प्रवाह्याय च नम हिरण्याय च प्रवत्साय च नमः कृगंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेष्ठ्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आहृदयाय च निवेष्ट्याय च नमः पागंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमो ऊर्व्याय च शून्याय च नमः पन्याय च पन्नसज्जाय च नमो वकरमाणाय चाभिघ्नते च नमः आख्यतते च प्रख्यतते च नमो वक्रिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजम्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः द्रापे अन्धसत्पते दरिद्रान्निलोहिता येषाम् वृषाणामेषाम् वशूनाम् माहेर्मा रोमो येषाम् किञ्चन मम याते रुद्रशिवातनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नामृजीवसे इमागम् रुद्राय तमसे कभर्जुने क्षयद्वीराय प्रभामहे मद्यम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातरम् मृणानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायेभिना तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमानमुक्षितम् मानो धीः पितरम् वोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषिमानो गोषुमानो अस्येषुवीरिषः वीरान्मानो रुद्रभामिनो वधीर्हविष्मन्तो नमसा विधेमते
आराते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रभस्मेते अस्तु रक्षा च नोऽधिजदेव ब्रूह्यथा च नः शर्मयच्छद्विवर्हाः स्तुहि श्रुतम् कर्त सदम् युवानम् मृगन्न भीममुपहर्तुमुग्रम् मृडाय हृत्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुश्रमेभ्यस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिव नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसानाजरपि नाकम् बिभ्रदागैः विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निपपन्तुताः सहस्राणि सहस्रधा बाहुवास्तव हेतयः तासामीशा न भगवः पराचीना मुखाकृधि सहस्राणि सहस्रजो ये रुद्राधिहोम्याम् तेषागुम् सहस्रजो जने वधन्वानि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भव अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाजलाः नीलग्रीवास्य दिगण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया विशिधासः कभर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सुगावन्तानि शङ्गिणः य एतावन्तस्य भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयोधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि ये शामन्नम् वातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोऽर्भास्तेभ्यो नभस्ते नो मृळयम् ददेयम् धिष्मायश्च नोऽद्वेष्टिलम् भोजम् भेदधामि स्वयम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वारुगमिव बन्धनान् भृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुतम् पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णो सजोषसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे बाणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मवोजश्च मे सहश्च मायुश्च मे जरा च आत्मा च मे धनोश्च मे जन्म च मे जमेऽङ्गानि च मे स्वानि च मे भरोवंश च मे शरीराणि च मे ज्येष्ठम् च महाधिपत्यम् च मे मन्युश्च मे भावश्च मेवश्च मेऽम्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रथिमा च मे भर्ष्मा च मे द्राघुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे त्विषश्च मे क्रीडा च मे बोधश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुहृदम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे
sukanjame supadhanjama adhanjama adhishchame kluptanjame kluptishchame madishchame sumadishchame sanjame mayashchame priyanjame nukamashchame kamashchame saumanasashchame bhadranjame shreyashchame vasyashchame yashashchame bhagashchame travinanjame yantajame dhattajame kshemashchame dhrutishchame vishwanjame mahashchame samvichchame jnatranjame soshchame prasoshchame siranjame layashchama ratanjame mrutanjame yakshmanjame ramayashchame jivadushchame dibhayatmanjame namitranjame जमे भयं जमे सुखं जमे शयनं जमे सूषा जमे सुदिनं जमे ऊर्च मे सौहृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सद्भिश्च मे समेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मौद्भिर्जं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णतरं च मे क्षयश्च मे कूजवाश्च मे अन्नं च मे क्षच्च मे ब्रीहयश्च मे जवाश्च मे माषाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माच मे मृत्तिकाच मे घरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शिवं च मे त्रपश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे विरुधश्च मौषधयश्च मे कृष्णभच्यं च मे कृष्णभच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कम्म च मे शक्तिश्च मे अर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विश्वश्च म इन्द्रश्च मे शनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे जौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च म उपागुंसुश्च मेऽन्तर्यामश्च म इन्द्रमायमश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धीज म आग्रजणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च श्च मे सारस्वतश्च मे पौष्णश्च मे पात्रीपदश्च मे हारीयोजनश्च मे युद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे सृजश्च मे चमधाश्च मे ग्रावाणश्च मे स्वरवश्च मौवरवाश्च मे धिषपणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृत्य म आधमनीयश्च म आग्नेयीर्घं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोणाशाश्च मे वजनाश्च मे वबृधश्च मे स्वनागारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे जौश्च मे शक्वरी रङ्गुलयाभिषश्च मे यज्ञेन कल्पन्तामृत्य मे साम च मे स्तोमश्च मे ययुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दृच्यवाच मे दृच्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्ठवाच मे पष्ठौही च मगुक्षा च मे वशा च मर्षभश्च मे वेहश्च मे लड्वां च मे धेनुश्च महायज्ञेन कल्पताम् प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पताम् ज्ञानायज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनोयज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम्
ekajame tisrasyame panchajame saptajame navajame ekadashajame trayodashajame panchadashajame saptadashajame navadashajame ekavigumshadishchame trayavigumshadishchame panchavigumshadishchame saptavigumshadishchame navavigumshadishchame ekatrigumshadishchame trayastrigumshadishchame chatasrasyame ashtaudame dvadashajame shodashajame vigumshadishchame chaturvigumshadishchame ashtavigumshadishchame dvatrigumshadishchame shatrigumshadishchame चत्वारिगुंशच्चमे चतुश्चत्वारिगुंशच्चमे अष्टाचत्वारिगुंशच्चमे वाजश्च प्रथमश्चापितश्च क्रतुश्च सुमश्च मूर्धाजम्यश्चान्ताजलश्चान्तश्च भौवनश्च भुवनश्चाधिपतिश्च ीडादेवहोर्मनर्यज्ञनेर्बृहस्पतिरुक्थामदानिषद्विश्वे देवासोऽग्रवाजः प्रतिर्मायुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतेम् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवावन्तु शोभायै पितरो नमो ॐ शान्ति शान्ति शान्तिः ॐ तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नास्त्वद्विपदे सञ्जतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभोमिम् विश्वतो भृत्वा अर्चतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् उताम्रतत्वस्येशानः विदन्धेनातिरोहति एतावारस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येहा भवात्पुनः ततो विश्वम् व्यक्रामद शासनानशने अभि तस्माद्विराडजायत विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिवधो पुरः यत्पुरुषेण हविषा देवायज्ञमतम्बत वसन्तो अस्यासीदाज्यम् ग्रीष्म यद्मः शरद्धभिः सप्तास्यासम्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् तम्बानाः अवध्नम् पुरुषम् वशुम् तञ्जज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संहृतम् मृषराज्यम् पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः हर्जस्वामानिजज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये देचो भयाततः जावोहजज्ञिरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषम् यदधुः व्यकल्पयन् मुखम् किमस्य कौ बाहो कामोरूपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहोराजन्यः कृतः ऊरोदस्य यद्वैश्यः पद्भ्यागुम् श्रोद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत
Nabhya asidantariksham Sheshnajau samavartata Padhyam ho merdishasrotrat Tathalotakum akalpayan Vedahametam purusham mahantam Adityavarnam tamasastu pare Sarvani rupani vichitya dhiraha Namani kurtva bhivadanujase Gata purastajyamuda jahara Shakra pravidvan pradishasyatasraha Tamevam vidvanamruta ihabhavati Nanyapantha ayanaya vidyate Yajnena yajyamaya janta devaha Tani dharmani prathamanyasam Tehanakam mahimanasajante Yatra purve sadhyasandhi devaha Adhyasambhodah prudhivyerasatya Vishwakarmanas samavartatadhi Tasyatvashta vidadhadrupameti Tatpurushasya vishwamaja namagre Vedahametam murusham mahantam Adityavarnam tamasah parastad Tamevam vidvanamruta ihabhavati Nanyah pantha vidyate janaya Prajapatishtyana digarbhe amtah Ajayavana bahudha vijayate Tasya dhira parijalanti yonim Marijinam padamichyandi vedhasah Yo deve bhyatapati Yo devanam gurohitah Purvayo deve bhyajatah Nama rujaya brahmaye Rujam brahman janayandah Deva agretata bravanna Yastvaivam brahmana vidyad Tasya deva asanvase Trishchale lakshmishchapatriyo Ahoratre vashve Nathatrani rupam Asvinauyatam Ishtam manishana Amum manishana Sarvam manishana Tachanjora vrnimahe Jatum yajnaya Jatum yajnapataye Daivi swastirastunaha Swastir manushebhyaha Urdhanjigatu bheshajam Shanna astudvipade Shanchatushpade Om Shanti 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 Om Hiranyavarnam Harinim Suparnarajatasrajam Chandram Hiranmayim Lakshmim Jataveto Mamavaha Tam Mahavaha Jataveto Lakshmim Anapagaminim Yasyam hiranyam vindeyam kamashvam purushanaham Ashvapurvam prathamadhyam hastinada prabodhinim Sriyam devim upakvaye srirma devir jushatam Kamsosvitam hiranyaprakara madranjulam vim truttam tappayandim Padme sthitam padmavannam tamiho bahvaye shriyam Chandram brabhasan jisasajvalam tem shriyam loke deva yushtam udharam Tam padmimim sharanamaham bravajye lakshmir menusya tantvam vrne Adityavarneta pasodhijato vanaspadistava vrukshodha vilvaha Tasya phalanita pasanudantu mayantarayasya bhajya alakshmi Upaitumam devasakah kirtishya maninasaha Pradurbhudasmirashresmin kirtimudhyantatatume Shuttipasamaram jeshthamalakshirna jayamyaham Abhotimasamaradhincha sarvani nirnatame gruhat
गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीकुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाकोचम् वाचः सत्यवधीमहे पशूनाकुम् रूपमन्नस्य महि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपस्रजन्तस्निग्धानि चिक्लीतवसमे गृहे निजदेवीम् मातरम् द्विजम् वासय मे कुले आद्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह आर्द्राम् यः करिणीम् जष्टिम् पिङ्गळाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वानविन्देयम् पुरुषानहम् यश्रियप्रयदा भूत्वा जुहुयालाद्यमन्नहम् श्रियः पञ्चदशर्जञ्ज श्रीकामस्तदञ्जपेद आनन्दः कर्दमश्चैव चिक्लेत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयम् श्रीदेव देवता पद्मानने पद्मभूरो पद्माक्षी पद्मसम्भवे त्वम् माम् भयस्व पद्माक्षी येन सौख्यम् लभाम्यहम् अश्वदायि च गोदायि हरधायि महाधने धनम् मे जुषताम् देवीम् सर्वकामार्थसिद्धये पुत्रपौत्रधनम् धान्यम् हस्तश्वाजा विगोरथम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम् चन्द्राभाल्लक्ष्मीमीशानाम् सूर्याभाम् श्रियमेश्वरीम् चन्द्रसूर्याग्निसर्वाभाम् श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैरते यसोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनि न क्रोधो न जमात्सर्यम् न लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसोक्तम् जपेत् सदा वर्षम् सुदेवि भावरिदिवो अभ्रस्य विद्युतः रोहम् सर्वबीजान्यपब्रह्मद्विषोदिः पद्मप्रिये पद्मनि पद्महस्ते पद्मालये पद्मदलाय दाक्षे विश्वप्रिये विष्णुमनोनकूले त्वत्पादपद्मम् महिषन्निधत्स्व यासा पद्मासनस्था विमलगटितटे पद्मपत्राय दाक्षे गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्माभिलाहेमरुम्भैः निच्चंसा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेवलिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मेर्मोक्षलक्ष्मेर्जयलक्ष्मेः सरस्वते श्रीलक्ष्मेर्वरलक्ष्मेश्च प्रसन्ना मम सर्वदा पदाङ्कुशोपाशमभीतिमुद्राङ्करैर्वहन्तीम् कमलासनस्ताम्
स्वालार्ककोटिप्रतिभान्त्रिनेत्राम् भजेऽहमम्बाम् जगदीश्वरीन्द्राम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिशस्यतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वन्नारायणकुम्भरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याताध्यानम् नारायणः परः यच्च किञ्चिज्जगत्सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यधोमुखम् अधो निष्ठ्यापि तस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगम् शिलाभिस्तुलम् वत्याकोशसन्निभम् तस्यान्ते सुशिरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभग्विभजम् तिष्ठन्नाहारमजरः कविः तिर्ययोर्ध्वमधस्यायैरश्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादतलमस्थगः तस्य मध्ये वह्निशिखा अणीयोऽर्ध्वाव्यवस्थितः नीलतो यतमध्यस्ताद्विद्युल्लेखे बभास्वरा नीवारशोकवद्धन्वीपीताभा स्वच्छणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सदिवः स हरिश्चेन्द्रस्वाक्षरः परमस्वराड् योपाम्बुष्पम् वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपाम्बुष्पम् पुष्पवान् प्रजावान् पशुवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति असं वै तपन्नपामायतनम्
ayatanavan bhavati yomashyatamaha ayatanam veda ayatanavan bhavati apova amashyatamaha ayatanam ayatanavan bhavati ya evam veda yopamayatanam veda ayatanavan bhavati chandramava apamayatanam ayatanavan bhavati yaschandramasa ayatanam veda ayatanavan bhavati apovai chandramasa ayatanam ayatanavan bhavati ya evam veda yopamayatanam veda ayatanavan bhavati nakshatrani va apamayatanam ayatanavan bhavati yo nakshatranam ayatanam veda ayatanavan bhavati apo vai nakshatranam ayatanam ayatanavan bhavati ya evam veda yo apamayatanam veda ayatanavan bhavati parjanyo va apamayatanam ayatanavan bhavati yah parjanyasyayatanam veda ayatanavan bhavati apo vai parjanyasyayatanam ayatanavan bhavati ya evam veda yo apamayatanam veda ayatanavan bhavati samvatsaro va apamayatanam ayatanavan bhavati yah samvatsarasyayatanam veda ayatanavan bhavati apo vai samvatsarasyayatanam ayatanavan bhavati yah evam veda yopsunabham pratishthitam veda prajeva tishthati kintad vishnar balamaho kadirtih kim parayanam eko yaddhara yaddevaha vejati rodasi ubhe vatad vishnar balamaho aksharad dirucchate kripadad dhara yaddevaha yadvishnore kamuttamam rajadhirajaya prasaya sahine namo vayam vai shravanaya kurmahe same kaman kamakamaya mahyam kameshwaro vai shravano dadato kuberaya vai shravanaya maharajaya namaha om tat brahma om tat dvayo om tat atma om tat satyam om tat sarvam om tat puran namaha andasyaradi bhoteshu guhayam vishyamurtisho tvam yajnyastvam vajatkarastvamindrastvagam rudrastvam vishnustvam brahmatvam prajapatih tvam tadapa abhojyadirasaurukam brahmabhurbhuvasvubhadom athaitam vishnave charam nirvapati yajna vai vishnu yajna evan tatah pratitishthati sotrajohi vishnave swaha yajnaya swaha pratishthaye swaheti narayanaya vidmahe vasudevaya dhimahi tanno vishnu prajodayat tatpurushaya vidmahe mahadevaya dhimahi tanno rudra prajodayat
ध्यानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्माधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो लक्ष्मीं क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतिमुद्राङ्करैर्वहन्तीम् कमलासनस्ताम् बालार्ककोटिप्रतिभाम् त्रिनेताम् भजेऽहमम्बाम् जगदीश्वरीणाम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गको स्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवः स्वमाम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो ममोन्मनाय नमः अघोरेभ्यो धघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशिर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्द्यः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्
Tatpurushaya vidmahe suvarna pakshaya dhimahi tanno garuda prajodayat Vedatmanaya vidmahe hiranya garbhaya dhimahi tanno brahma prajodayat Narayanaya vidmahe vasudevaya dhimahi tanno Vishnu prajodayat Vajranakhaya vidmahe dikshanagushtraya dhimahi tanno Narasigumha prajodayat Bhaskaraya vidmahe mahajyutikaraya dhimahi tanno Aditya prajodayat Vaishvanaraya vidmahe lalilaya dhimahi tanno agri prajodayat Katyayanaya vidmahe kanyakumari dhimahi tanno durgi prajodayat Om Swasti prajabhyah paripalayantam Nyayena margena mahim mahishah Go brahmane bhyas shubhamastu nityam Lokas samastah shukhino bhavantu Kale varshatu parjanyah Prithivi sasya chalini Deshoyam krobharahitah Brahmanah santu nirbhayah Aputrah putrinah santo, putrinah santo pautrinah, adhanah sadhanah santo, jivantu jaradam syatam. Om shanti shanti shantihi, sarve janah sukhino bhavanto, hari om.